पंचराज्येषु सम्पन्नेभ्यः विधानसभा निर्वाचनेभ्यः मतगणना श्वः मतगणना केन्द्रेषु विधीयन्ते सज्जताः सुरक्षायाः सुदृढ व्यवस्थाः चापि क्रियन्ते। केन्द्रीय कृषि कृषक कल्याण मंत्री नरेन्द्र सिंह तोमरः अद्य ऐषमः पूसा कृषि विज्ञान मेलकम् उद्घाटयिष्यति। मेलकस्य विषयः प्रविधि ज्ञान माध्यमेन आत्मनिर्भरः कृषकः इति अस्ति। प्रधानमन्त्रिणः दूरभाषमाध्यमेन नीदरलैण्डस्य समकक्षेण समं संवादः। द्वौ नेतारौ प्रवर्तमानां यूक्रेन स्थितिं चर्चितवन्तौ। यूक्रेन संकटस्य समाधानं केवलं कूटनीतिक संवादमाध्यमेनैव सम्भवम् इत्युक्तवान् प्रधानमन्त्री मोदी। यथाशीघ्रं युद्धावसानाय अपि आशा प्रकटिता। सूमी क्षेत्रे निरुद्धानां भारतीयानां परित्राणे महती सफलता। सूमीतः पोल्टावां ततः च पुनः रेलयानैः पश्चिमीय यूक्रेनं यान्ति छात्राः। रूसमालक्ष्य अतोपि कठोरः आर्थिक प्रतिबन्धः। अमेरिका ब्रिटेन इति देशद्वयेन रूसतः तैल वाति ऊर्जा संबन्धितेषु आयातेषु प्रवर्तितः पूर्ण प्रतिबन्धः। अमेरिकीय राष्ट्रपतेः घोषणा। यूक्रेनाय अग्रे अपि सैन्य सहायतायाः अन्यावश्यक सहायतायाः संकल्पः अस्ति। यूक्रेनस्य राष्ट्रपतेः जेलेन्स्की इत्येतस्य ब्रिटिश संसदि सम्बोधनम्। अन्तं यावत् रूसेन समं संघर्षस्य संकल्पः व्यक्तः। ब्रिटिश प्रधानमन्त्री बोरिस जॉनसन अपि यूक्रेनाय सर्वसम्भव सहायताम् आश्वासितवान्। अभिवादये, अहमस्मि दीप्ति शर्मा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः। पंचराज्येषु उत्तर प्रदेश, उत्तराखंड, गोवा, पंजाब, मणिपुरेषु सद्यः सम्पन्नेभ्यः विधानसभा निर्वाचनेभ्यः श्वः मतगणना भविष्यति। मतगणना केन्द्रेषु सज्जताः विधीयन्ते। तत्र सुरक्षायाः सुदृढ व्यवस्था चापि प्रकल्पिता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी दूरभाषमाध्यमेन नीदरलैण्डस्य स्वीय समकक्षेण मार्क रूट इत्यनेन समं संवादं समाचरितवान्। द्वौ अपि नेतारौ प्रवर्तमानां यूक्रेन स्थितिं चर्चितवन्तौ। अथ यूक्रेन देशे अनुदिनं प्रवर्तमानं मानवीयं संकटम् आलक्ष्य स्वीयां चिन्तां प्रकटितवन्तौ। प्रधानमन्त्रिणा एतस्मिन् विषये भारतस्य सततं प्रयासः पुनरुदीरितः यत् यूक्रेन संकटस्य समाधानं केवलं कूटनीतिक संवादमाध्यमेन एव सम्भवमस्ति। अत्रान्तरे तेन रशिया यूक्रेनयोः मध्ये अनुवर्तमानं संवादम् आधृत्य तोषः प्रकटितः। संकटस्य त्वरितं समाधानं च तेन आश्वासितम्। प्रधानमन्त्री मोदी भारतीयानां यूक्रेनस्य विवादग्रस्तस्थलेभ्यः परित्राणाय प्रवर्तमानस्य अभियानस्य प्रगतिविषये अपि स्वीय समकक्षं संसूचितवान्। सममेव श्रीमोदी यूक्रेन देशे युद्धकारणात् दुष्प्रभावितानां सहायतायै भारतपक्षतः औषधानि समेत्य अन्य आवश्यक वस्तूनाम् आपूर्ति विषये अपि मार्क रूट इत्यमुं बोधितवान्। यूक्रेन देशात् भारतीयान् प्रत्यानेतुम् अभियानं गंगा सततं जायमानमस्ति। यूक्रेनस्य सूमी नगरे यत्र भीषण संघर्षः प्रचलति ततः अपि भारतीयाः छात्राः सुरक्षितरूपेण प्रत्यानीताः। ध्यातव्यमस्ति यत् 600 छात्राः ततः प्रत्यानीताः। 80तः अपि अधिकैः विमानैः अधुना यावत् 18,000 अधिकाः भारतीयाः ततः प्रत्यानीताः। अमेरिका देशः रूसेन समं वाति तैलोर्जा सम्बन्धेषु सकलेषु आयातेषु प्रतिबन्धं प्रवर्तितवान् अस्ति। अमेरिकायाः राष्ट्रपतिः जो बाइडेन इत्यसौ कथितवान् यत् वयं रूसेन समं वाति तैलोर्जायाः आयातेषु प्रतिबन्धं प्रवर्तयामः। सः प्रतिपादितवान् यत् एतेन प्रतिबन्धेन समं वयम् अग्रे वर्धामहे। एतत् मन्यामहे यत् कतिपय यूरोपीय सहयोगिनः अस्माभिः सह सम्मेलनस्य स्थितौ न सन्ति। The United States produces far more oil domestically than all the European countries combined. In fact, we're a net exporter of energy.
So we can take this step when others cannot. But we're working closely with Europe and our partners to develop a long-term strategy to reduce their dependence on Russian energy as well. Our teams are actively discussing how to make this happen, and today we remain united. We remain united in our purpose to keep pressure mounting on Putin and his war machine. This is a step that we're taking to inflict further pain on Putin. राष्ट्रपतिः जो बाइडेन एतदपि उक्तवान् यत् अमेरिका देशेन रूसस्य विरोधे प्रतिबन्धेषु सर्वाधिकः कठोरः पदक्रमः उत्थापितः अस्ति। एतेन रूसस्य अर्थव्यवस्था अपि शिथिला भविष्यति। We are enforcing the most significant package of economic sanctions in history, and it's causing significant damage to Russia's economy. It has caused Russian economy to, frankly, crater. The Russian ruble is now down to 50%, by 50% since Putin's announced his war. 1 ruble is now worth less than 1 American penny. 1 ruble is less than 1 American penny. And preventing Russia's central bank from propping up the ruble and to keep its value up. They're not going to be able to do that now. अमेरिकीयेन राष्ट्रपतिना घोषितं यत् अमेरिका यूक्रेन देशाय सैन्य सहायता मानवीय सहायता पुनरपि प्रदास्यति। ब्रिटेनस्य प्रधानमन्त्रिणा बोरिस जॉनसनेन संसदि आश्वासितं यत् यूक्रेन देशाय साहाय्य प्रदानं पूर्ववत् एव चलिष्यति। सममेव रूसदेशेन साकं तैलस्य आयाते प्रतिबन्धाः घोषिताः। तेन कथितं यत् ब्रिटेन साकमेव अन्य सहयोगी देशाः अपि यूक्रेन देशाय शस्त्राणि प्रदास्यन्ते। Britain and our allies are determined to press on with supplying our Ukrainian friends with the weapons they need to defend their homeland as they deserve. To press on with tightening the economic vice around Vladimir Putin, and we will stop importing Russian oil, Mr. Speaker, and my right honourable friend, the Business Secretary, will update the House on that tomorrow. And we will employ every method that we can, diplomatic, humanitarian and economic, Mr. Speaker, until Vladimir Putin has failed in this disastrous venture and Ukraine is free once more. रूसदेशेन साकं जायमाने युद्धस्य अन्तरे एव यूक्रेन देशस्य राष्ट्रपतिः व्लादिमीर जेलेन्स्की आभासीय माध्यमेन ब्रिटिश संसदः सदस्यान् सम्बोधितवान्। तेन कथितं यत् वयं कस्यामपि स्थितौ स्वीयानि शस्त्रास्त्राणि नैव समर्पयिष्यामः। And where, if not here to remind you, the words that Great Britain have already heard, which are relevant again. We will not give up and we will not lose. We will fight till the end. We will fight at sea, we will fight in the air. We will defend our land, whatever the cost. We will fight in the forests, in the fields, on the shores, in the cities and villages. On the streets, we will fight on the hills. I want to add personally, we will fight everywhere, on the terracoons, on the banks of Kalmois and Dnieper. And we will not give up. प्रधानमंत्री नरेंद्र मोदी गतदिने वित्तपोषणम् अथ आकांक्षात्मकार्थव्यवस्था विषयकम् अधिकृत्य एकं सम्मेलनं सम्बोधितवान्। सम्बोधनारम्भे सर्वादौ प्रधानमन्त्री जनेभ्यः अन्ताराष्ट्रिय महिला दिवसस्य शुभाशयान् प्रदत्तवान्। प्रधानमन्त्री कथितवान् यत् गौरवावहः अयं विषयः अस्ति यत् भारतस्य वित्तमन्त्री अपि एका महिला एव अस्ति, या हि खलु देशस्य उत्कृष्टाय महतीं प्रगतिशीलां वित्तव्यवस्थां प्रदत्तवती। अंतर्राष्ट्रीय महिला दिवस, आप सबको शुभकामनाएं। और ये भी गौरव की बात है कि हम आज जब बजट के संदर्भ में चर्चा कर रहे हैं तो भारत जैसे विशाल देश की वित्त मंत्री भी एक महिला है, जिसने इस बार देश को बड़ा प्रगतिशील बजट दिया है। साथियों, 100 साल में आई सबसे बड़ी महामारी के बीच भारत की अर्थव्यवस्था फिर से गति पकड़ रही है। ये हमारे आर्थिक फैसलों,
और हमारी अर्थव्यवस्था की मजबूत बुनियाद का प्रतिबिंब है। प्रधानमंत्री कथितवान् यत् प्रवर्तमान वर्षीये वित्तसंकल्पे प्रशासनेन अर्थव्यवस्थायाः द्रुतगत्या विकासाय अनेके पदक्रमाः उत्थापिताः सन्ति। श्रीमोदी उक्तवान् यत् देशः आत्मनिर्भर भारताभियानं प्रचालयति। अस्माकं देशस्य निर्भरताम् अपरेषु देशेषु न्यूनीकर्तुं विचारविमर्शः आवश्यकः अस्ति। प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् वर्तमान समये महिलाः कौशलयुताः सन्ति। एषा एव कुशलता तेषां परिवाराणां शक्तिं संवर्धयति। प्रधानमंत्री गतदिने दृश्य श्रव्य माध्यमेन गुजरातस्य कच्छ नगरे महिला सन्त शिविरे एकां संगोष्ठीं संबोधितवान्। स्वीय संबोधनकाले प्रधानमन्त्रिणा कच्छ नगरस्य महिलाभिः जलसंरक्षणाय कृतानि कार्याणि अपि स्मृतानि। उक्तं यत् अत्रत्यानां महिलानाम् उपलब्धयः जगति प्रसिद्धाः सन्ति। केन्द्रीय मन्त्रिणा हरदीप सिंह पुरी इति एतेन दिल्ल्याम् आयोजितायां वार्ताहर सभायां कथितं यत् ऑपरेशन गंगा इति अभियानान्तर्गतं संकटापन्नाः भारतीयाः यूक्रेन देशात् प्रत्यानीताः। तेन कथितं यत् केन्द्रप्रशासनस्य सर्वैः मन्त्रालयैः विभागैः च मिलित्वा इदम् अभियानं सफलीकृतम्। सः उक्तवान् यत् प्रशासनेतर वायुसेवया अपि अस्मिन् अभियाने महत् योगदानं दत्तम्। एक हमारे युवा नेता हैं, वो अक्सर ये कहते हैं कि अपना जल्दी टैंक भरवा लीजिए, जल्दी टैंक भरवा लीजिए, अब चुनाव तक टाइम है। बिकॉज ऑफ टेंशन एंड मिलिट्री एक्शन इन यूक्रेन ये बढ़ गया है। तो इसका निर्णय, इस पर निर्णय तो ऑयल कंपनीज लेंगी, पर इसमें यह कहना क्योंकि चुनाव के कारण हमने रोका हुआ था, ये बात मैं समझता हूं कि थोड़ी समझदारी से अनकनेक्टेड है। थोड़ा हो सकता है ये ऑयल कंपनीज को निर्णय लेना होगा, उनको भी तो सरवाइव करना है। कोई तेल की कमी नहीं आने देंगे हम। वी विल मेक श्योर दैट आवर एनर्जी रिक्वायरमेंट्स आर मेट। रिजर्व बैंकस्य अध्यक्षः शक्तिकांत दासः सुदूरवर्तीषु क्षेत्रेषु निवसद्भ्यः जनेभ्यः UPI 123 पे इति अनुप्रयोगस्य शुभारम्भं कृतवान्। अनेन ग्रामीणक्षेत्रेषु अपि अंकीय वित्तदानाय अवसराः प्राप्स्यन्ते। येषां समीपे आधुनिकदूरभाषयन्त्रं न वर्तते ते अपि अनेन अनुप्रयोगेन धनदानं कर्तुं शक्नुवन्ति। द्विधा ओलंपिक पदक विजेत्री PV सिन्धुः जर्मन ओपन सुपर 300 बैडमिंटन स्पर्धायाः आरम्भे विजयम् अधिगतवती। सप्तमवरीयता प्राप्तया सिन्धु इत्यनया प्रथमायाम् एव पाल्यां थाईलैण्डस्य जगतः प्रसिद्धां क्रीडिकां बुसानन इत्येषां पराजितवती। किदाम्बी श्रीकान्तः कोविड संक्रमितः अस्ति इति ध्यात्वा विश्व चैम्पियनशिप स्पर्धायाः अनन्तरं क्रीडातः बहिः अस्ति। अष्टमधा वरीयता प्राप्तेन भारतीयेन क्रीडकेन श्रीकान्तेन प्रथमायां स्पर्धायां फ्रांसस्य ब्राइस लिवर्डेज सम्मुखीकृतवान् आसीत्। श्रीकान्तेन स्पर्धेयं विजिता आसीत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। गरीब को सस्ती दवाएं